देवी देवीमाहात्म्यम् अध्यायम् मून महिषासुरवधम् ऋषिरुवाच निहन्यमानं तत्सैन्यम् अवलोक्य महासुरा सेनानीचिक्षुरकोपाद्योधुमधाम्बिका स देवीं शरवर्षेण ववर्षसमरे सुरा यथा मेरुगिरे शृङ्गम् तोयवर्षेण तोयदा तस्य चित्वा तदो देवी लीलयैव शरोत्करान् जघान् तुरगान्बाणैर्यन्धारं चैव वाजिना चिच्छेदच्चदनुसद्यो ध्वजं चादिसमुच्छ्रितं चैव गात्रेषु चिन्नदन्वानमाशुगै स चिन्नदन्वाविरधो हदा शोहदसारथी अभ्यधावद दा तां देवी गड्गचर्मधरोऽसुरा सिंहमाहत्य गड्केन मूर्धनी आजखानभुजेसव्यी देवीमप्यदिवेगवान् तस्य गद्गो भुजं प्राप्या पफालनृपनन्दना ततो जग्राहशूलं सा कोपादरुणलोचना चिक्षेभज तदस्तत्तु भद्रकाल्यां महासुरा जाजुल्यमानं तेजोऽपि रविबिम्बमिवाम्बरात् दृष्ट्वा तदापदच्चूलं देवी शूलममुञ्चदा तेन तच्च तदानीदं शूलं स च महासुरा हदे तस्मिन् महावीरी महिषस्य च मोपदौ आजगामगजारूढा चामरस्त्रितशार्धना सोऽभिशक्तिं मुमोचाधा देव्यास्तामम्बिकादृतं ओङ्गाराभिहदाम्भूमौ पादयामास निष्प्रभाम् भग्नां शक्तिं निपतितां दृष्ट्वा क्रोधसमन्विता शिक्षे बच्चामरः शूलं बाणैस्तदभि साचिनद् तदसिंहसमुत्पत्त्या गजकुम्भान्धरस्थिता बाहुयुद्धेन युयुधे तेनोच्चैस्त्रितशारिणा युध्यमानौ तदस्तौ तु तस्मान्नाकान्महीं गतौ युयुधादेदि संरब्धौ प्रहारैरदि दारुणै ततो वेगाद्गमुत्पत्त्या निभत्य च मृकारिणा करप्रहारेण शिरश्चामरस्य पृथकृतम् उदग्रश्च गणैर्देव्या शिलावृक्षादिबिर्हदा दन्तमुष्टितलैश्चैव कराळश्च निबातिता देवी क्रोध्वागदापादेशूर्णयामास चोदं बाष्कळं भिन्दिपालेन बाणैस्ताम्रं तदान्धकम् उग्रास्यमुग्रवीर्यं च तदैव च महाहनुं त्रिनेत्रा च त्रिशूलेन जघानः परमेश्वरी बिड्डालस्यासिनाकायात् पादयामास वैशिरा दुर्धरं दुर्मुगं चोभौ शरैर्मिन्येयमक्षयम् एवं संक्षीयमाणे तु स्वसैनी महिषासुरा माहिषेण सुरूपेण त्रासयामास काश्चित्तुण्डप्रहारेण खुरक्षेभैस्तदापरान् लाङ्गूलताडितांश्चान्यान् शृङ्गाभ्यां च विदारितान् वेगेन काश्चिदपरान् नादेन भ्रमणेन च निःश्वासपवने पादयामास भूतले निपात्य प्रमदानीकम् अभ्यदावद सिंहं हन्तुं महादेव्या कोपं चक्रे तदोऽका सोऽभि कोपान् महावीर्या खुरक्षुण्णमहीतला शृङ्गाभ्यां पर्वतानुचा शिक्षे वच्चननाथ च वेगभ्रमणविक्षुण्णा महीतस्य व्यशीर्यथा लाङ्गुलेनाहदश्चाभ्य प्लावयामास सर्वदा दुधशृङ्गविभिन्नाश्च खण्डं खण्डं ययुर्घना श्वासानिलास्ताशदशो निभे इति क्रोधसमात्मादा मा बदन्दसुरं दृष्ट्वा सा चण्डिकाकोपं तद्वधाय तदाकरोत् सा क्षिप्त्वा तस्य वैपाशं तं बबन्धमहासुरं तत्याजमाहिशंरूपं सोऽबिबद्धो महामृदे तदसिंहोऽभवत्सद्यो यावत् तस्याम्बिकाशिरा चिनत्ति तावत् पुरुषा घट्गपाणीरदृश्यदा तद पुरुषं, देवी चिच्छेदसायकै तं घट्गचर्मणासार्धं तदा सोभोन्महागजा हरेण च महासिंहं तं च कर्षदस्तु करं देवी घड्गेन निरकृन्ददा तदो महासुरो भूयो माहिषं वपुरास्तिता तथैव शोभयामासा त्रैलोक्यं सचराचरं तद जगन्मादा चण्डिकापानमुत्तमं पभवपुन पुन पुनश्चैव जहासारुणलोचना ननर्दचासुरस्सोऽपि बलवीर्यमदोधता विषाणाभ्यां चिक्षेपा चण्डिगां प्रतिभूधरान् सा च तान् प्रहिदां तेन चूर्णयन्दीशरोत्करे उवाजतं मदोदूदा मुखराघाकुलाक्षरम् देव्युवाजा घर्ज घर्जक्षणं मोढा मधु यावत् पिबाम्यहं मया त्वयि ह देत्रैव घर्जिष्यन्द्या शुदेवता एवमुक्त्वा समुत्पत्त्या सारूढातं महासुरं पादेनाक्रम्य कण्डे च शूलेनैनमदाडयत् तदसोऽपि पदाक्रान्तस्तया निजमुगात्तता अर्धनिष्क्रान्त एवासी देव्या वीर्येण संवृता अर्धनिष्क्रान्त एवासौ युध्यमानो महासुरा तया महासिना देव्या शिरश्चित्त्वानि पातिता ततोहाकृतं सर्वं दैत्यसैन्यं न नाशतत् प्रहर्षं च परं जग्मो सकला देवतागणा तुष्टुवुस्तां सुरा देवी सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपदयो ननृदुश्चाप्सरोगणा श्रीमार्कण्डेयपुराणे सावर्णिके मन्योन्दरे देवी माहात्म्ये तृतीयः